ॐ श्रीमहाधन्वन्तरये नमः। ॐ आदिदेवाय नमः। ॐ सुरासुरवन्दिताय नमः। ॐ वयस्थापकाय नमः। ॐ सर्वामयध्वंसकाय नमः। ॐ भयापहाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ विविध औषधदात्रे नमः। ॐ सर्वेश्वराय नमः। ॐ शङ्खचक्रधराय नमः। ॐ अमृतकलशहस्ताय नमः। ॐ शल्यतन्त्रविशारदाय नमः। ॐ दिव्यौषधधराय नमः। ॐ करुणामृतसागराय नमः। ॐ शुभकराय नमः। ॐ शस्त्रक्रियाकुशलाय धराय नमः। ॐ धीराय नमः। ॐ निरीहाय नमः। ॐ शुभदाय नमः। ॐ महादयाळवे नमः। ॐ शाङ्गागदवेदवेद्याय नमः। ॐ पिशक्तमाय नमः। ॐ प्राणदाय नमः। ॐ विद्वत्पराय नमः। ॐ आर्तत्राणपरायणाय नमः। ॐ आयुर्वेदप्रचारकाय नमः। ॐ अष्टाङ्गयोगनिपुणाय नमः। ॐ जगत्तुत्तारकाय नमः। ॐ अनुत्तमाय नमः। ॐ सर्वज्ञाय नमः। ॐ श्रीविष्णवे नमः। ॐ समानादिगवर्जिताय नमः। ॐ सर्वप्राणसुकृते नमः। ॐ सर्वमङ्गलकराय नमः। ॐ सर्वार्थदात्रे नमः। ॐ महामेधाविने नमः। ॐ अमृतवाय नमः। ॐ सत्यसन्धाय नमः। ॐ आश्रितजनवत्सलाय नमः। ॐ अमृताशाय नमः। ॐ अमृतवपुषे नमः। ॐ प्राणनिलयाय नमः। ॐ पुण्डरीकाक्षाय नमः। ॐ लोकाध्यक्षाय नमः। ॐ प्राणजीवनाय नमः। ॐ जन्ममृत्युजरादिकाय नमः। ॐ सद्गतिप्रदाय नमः। ॐ महोत्साहाय नमः। ॐ समस्तभक्त सुखदात्रे नमः। ॐ सहिष्णवे नमः। ॐ सिद्धाय नमः। ॐ समात्मने नमः। ॐ वैद्यात्माय नमः। ॐ वैद्यरत्नाय नमः। ॐ अमृत्यवे नमः। ॐ महागुरवे नमः। ॐ अमृतांशोद्भवाय नमः। ॐ क्षेमकृते नमः। ॐ वंशवर्धनाय नमः। ॐ वीतभयाय नमः। ॐ प्राणप्रदाय नमः। ॐ क्षीराब्धिजन्मने नमः। ॐ चन्द्रसहोदराय नमः। ॐ सर्वलोकैकवन्दिताय नमः। ॐ परब्रह्मणे नमः। ॐ यज्ञपोक्त्रे नमः। ॐ पुण्यश्लोकाय नमः। ॐ पूज्यपादाय नमः। ॐ सनातनमयाय नमः। ॐ स्वस्तिताय नमः। ॐ दीर्घायुष्कारकाय नमः। ॐ पुराणपुरुषोत्तमाय नमः। ॐ अमरप्रभवे नमः। ॐ अमृताय नमः। ॐ नारायणाय नमः। ॐ औषधाय नमः। ॐ सर्वानुकूलाय नमः। ॐ शोभनाचनाय नमः। ॐ लोकबन्धवे नमः। ॐ नानारोगार्तिभञ्जनाय नमः। ॐ प्रजानां जीव हेतवे नमः। ॐ प्रजारक्षणदीक्षिताय नमः। ॐ शुक्लवाससे नमः। ॐ पुरुषार्थप्रदाये नमः। ॐ प्रशान्तात्मने नमः। ॐ भक्तसर्वार्थसाधकाय नमः। ॐ भोगभाग्यप्रदात्रे नमः। ॐ महेश्वर्यदायकाय नमः। ॐ लोकशल्यहृदे नमः। ॐ चतुर्भुजाय नमः। ॐ नवरत्नविभूषिताय नमः। ॐ निःसीममहिम्ने नमः। ॐ गोविदानां पतये नमः। ॐ दिवोदासाय नमः। ॐ प्राणाचार्याय नमः। ॐ पिशङ्मणये नमः। ॐ त्रैलोक्यनाथाय नमः। ॐ भक्तिगम्याय नमः। ॐ तेजोनिधये नमः। ॐ कालकालाय नमः। ॐ परमार्थगुरवे नमः। ॐ जगदानन्दकारकाय नमः। ॐ आदिवैद्याय नमः। ॐ श्रीरङ्गनिलयाय नमः। ॐ सर्वजनसेविताय नमः। ॐ लक्ष्मीपतये नमः। ॐ सर्वलोकरक्षकाय नमः। ॐ कावेरीस्नानचन्दुष्टाय नमः। ॐ सर्वाभीष्टप्रदाय नमः। ॐ श्री नमो भगवते। वासुदेवाय। ॐ श्रीमहाधन्वन्तरये।